विघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो दिक्षीणकेभ्यो नमो विचिन्वतेभ्यो नमः आनिर्हतेभ्यो नमः आनीवकेभ्यः द्रापे अग्रसस्पते दरिद्रण्णीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मारोमो येषां किञ्चनाममत् या ते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसेकपद्दिने जयद्वीराय प्रवरामये मतिम् यथा नश्चमसद्विपदे चतुष्पदे विश्वं पुष्पं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृतिश्च यद्वीराय नमसा विधेमते यच्छं च योऽस्य मरुळाय जे पिता तदस्याम तव रुद्रप्रणीतौ। मा।